संस्थं नमामि। चतुर्थः इदानीं किमासीत् वैश्वरूप्य संक्षेपः। तो भगवतः शक्तेः द्वैविध्यं पुरा भगवतः आनंदादि शक्तेः अविनाभावभूतायाः भावाभावानुगामिन्याः शक्तेः वर्णनम् आसीत्, निरूपणम् आसीत्। तदनन्तरं शक्तिः शक्तिमाश्च अस्मिन् मते भिन्नाः। शक्तिः शक्तिमतः भिन्ना वर्तते। पांचरात्र आगमेषु शक्तिः शक्तिमान् इत्यस्मात् भिन्ना, किन्तु ये भेदः कीदृशः वर्तते तत् विचारमर्हति। यतो हि स्वातन्त्र्यरूपेण विष्णुपत्नीयम् अद्भुता भवद्भावस्वरूपेण तत्त्वमेकं विवोदितो तत्र इवकारेण एकैव तत्त्वः भवत्स्वरूपेण भावस्वरूपेण च एकैव तत्त्वम् उदितम्। किन्तु स्वातन्त्र्येण स्वरूपेण सा विष्णुपत्नी इयम् अद्भुता यतो जगद् भविष्यन्ति क्वचित् उन्मेषं पृच्छति। अर्थात ब्रह्मणः परमेष्ठिनः नारायणशब्दवाच्यात् शक्तिः महालक्ष्मी इति नामधेया शक्तिः सा भिन्ना वर्तते। यतो हि सर्वं पंचकृत्यम् उत्पत्ति स्थिति लय तिरोधान अनुग्रह इति पंचकृत्यानां कर्तृत्वं भगवत्या एव तावत् वर्तते। वैखानसागमे अपि तत्र उक्तं प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वशः अहंकार विमूढात्मा कर्ताहम् इति मन्यते। गीतासु अपि प्रोक्तं तत्रैवं सति कर्तारम् आत्मानं केवलं तु यः पश्यत्य कृतबुद्धित्वात् न स पश्यति दुर्मति। अन्यत्रापि आत्मनः परमाद्भंग्या परमात्मनश्च कर्तृत्वं न भवति। अतएव शक्तिशक्तिमतोर्भेदः अत्र विवक्षितम्। शक्तेः द्वैविध्यं भूतिशक्तेः त्रैविध्यं। क्रियाशक्तिः भूतिशक्तिः इति द्विविधा भेदः। भूतिशक्तिश्च पुनः त्रिविधा। अव्यक्तशक्तिः कालशक्तिः पुरुषशक्तिः पुंभावा तेषां रूपं प्रवक्ष्यते। अद्य अस्य विस्तारः भविष्यति। क्रियाशक्तेः भूतशक्ति प्रवर्तकत्वम्। तो येषां भूति परिवर्तकः क्रियाशक्तिः। क्रियाशक्तेः क्रियाख्यो यो अयम् उन्मेषः स भूति परिवर्तकः लक्ष्मीमया प्राणरूपो विष्णोः संकल्प उच्यते। यह क्रियारूप क्रिया इति पदवाच्य उन्मेषः भवति स भूतिशक्तिः। यतो हि क्रिया और विभूति इति अनयोः का संबंधः अन्योन्य प्रेर्य प्रेरकत्व संबंधः वर्तते। ऐर्बुद्धस्य भगवतः मते क्रियाशक्तिः लक्ष्मीमयः प्राणरूपः विष्णोः संकल्पः और क्रियारूपः यः उन्मेषः स भूतिशक्तेः परिवर्तकः प्रवर्तकत्वम्। परिवर्तक एव प्रवर्तकत्वं। कश्चित् परिवर्तकः प्रवर्तकः इत्यनयोः ऐक्यं भवति अर्थतः। रामसलाई महाभाग प्रवर्तकः अच्छा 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 ओहो। तो अत्र एकस्मिन्नेव अर्थे स्वीकृतम् अस्ति प्रवर्तकत्वं परिवर्तकत्वं। स्वातंत्र्य मूल इच्छात्मा प्रेक्षारूप क्रियाफलः उन्मेषो यः सुसंकल्पः सर्वत्र व्याहतः कृतौ अव्यक्त काल पुंरूपां चेतना चेतनात्मिकां भूतिं लक्ष्मीमयीं विष्णो शक्तिं संभावयत्यसौ। एतावता भूतिशक्तिः परिभाषिता। भूतिपरिवर्तकः यः क्रिया भवति स क्रिया लक्ष्मीमयः लक्ष्मीरूपः प्राणरूपः सर्व यं वै श्वसन्तमनु जातयुत् श्वसन्ति इत्यादि रीत्या यत् प्राणशक्तिः पुरा प्रोक्तं सा विष्णोः संकल्प उच्यते। संकल्पः अत्र चैतन्यं यं वै
यम चेकितान मनुजातय उच्चिकन्ति इत्यादि रीत्या संकल्पः चिति संज्ञाने ज्ञानात्मकः संकल्पः इति उच्यते। स्वातन्त्र्यमूलम् इच्छायाः स्वातन्त्र्यमूलं प्रेक्षा रूपः क्रियाफल। प्रेक्षा पुरा परिभाषितं प्रेक्षा एव भवति सुदर्शनम्, दर्शनं भवति प्रेक्षा। तत्र सुप्रत्ययस्य अस्य कस्मिंश्चित् अर्थविशेषे ग्रहणं भवति। बहुस्याम् इति संकल्पं संकल्पं भजते तत् सुदर्शनम्। सुदर्शनम् इत्यस्य बहुस्याम् इति संकल्पः सुदर्शनं भवति। प्रेक्षा अत्र भवति। प्रेक्षा हि नाम दर्शनम्, प्रेक्षा हि नाम दर्शनम्। भूतिं लक्ष्मी एतावता ये क्रिया शक्ति परिभाषिता। तदनन्तरं भूतिशक्तिः अग्रे वक्ष्यते। भूतिशक्तिः किं? लक्ष्मीमयीं विष्णो शक्तिं संभावयत्यसौ अव्यक्तं परिणामेन कालं कलनकर्मणा। अत्र भूतिशक्तेः भूतेः अपि भूति इत्यस्यापि लक्ष्मीमयत्वं प्रोक्तम्। अर्थात् लक्ष्मी एव भगवती, लक्ष्मी यद्वा महालक्ष्मी भगवती एव क्रियारूपेण भूतिरूपेण च स्वात्मानम् आविष्करोति। भूतिं लक्ष्मीमयीं विष्णोः शक्तिं संभावयत्यसौ अव्यक्तं परिणामेन कालं कलनकर्मणा। सा भूतिः लक्ष्मीमयी शक्तिः विष्णोः शक्तिं संभावयति। कीदृशीं शक्तिं? परिणामेन अव्यक्तं, कालस्य कलनकर्मणा कलनात्मकत्वात् कालं परिभावयति। भोजनोद्योगैः सर्गैः संयोजयत्ययं पुरुषम्। एवं सा एव भूतिः लक्ष्मीमय्या विष्णोर्शक्तिर्वर्तते। सा अव्यक्तरूपेण कालरूपेण पुरुषरूपेण च स्वात्मानं आविर्भवति, आविष्करोति। स्वात्मानं सा एव त्रिधा कृतिं भजति। सामर्थ्यत्रितयादानात् वियोजयति संचरे विषमे परिणामे यत् सामर्थ्यं त्रिगुणात्मनः। तृतयादानात् सामर्थ्यत्रितयादानात् त्रिविधं सामर्थ्यं यत् त्रिविधं सामर्थ्यम् अव्यक्तं कालं पुरुषम् एतेषां यत् सामर्थ्यं भवति वियोजयति संचरे सृष्टिकाले वियोजयति संचरे विषमे परिणामे यत् सामर्थ्यं त्रिगुणात्मनः सामर्थ्य तृतयादानात् इत्यस्य अर्थः मन्ये ज्ञानेच्छा क्रिया इति सामर्थ्यदानात् में अर्थः एवं विधा अर्थः प्रतीयते। हिन्द्यां किमस्ति कृष्णन् जी? कृष्णन् महाभाग निर्गत। पुरुषं भोजनोद्योगैः सर्गे संयोजयत्यपि विषमे सृष्टौ दधाति तत्तस्मिन् विपर्यासं च संहृतौ अव्यक्त पुरुषोद्योग संयोजन विधिक्रमम्। सृष्टिक्रमे सृष्टि समये तस्मिन् विपर्यासं च संहृतौ, तस्मिन् दधाति सामर्थ्यं बलं दधाति और विपर्यासं संहृतौ संहार समये तस्य विपरीतं भवति। अर्थात गुणानां बलानां संवरः क्रियते। अव्यक्त पुरुषोद्योग संयोजन विधिक्रमं काले दधाति सर्गादौ विपर्यासं च संहृतौ पुंसश्च बुद्धिसामर्थ्यम् असामर्थ्यं च भोजने संकल्पः कुरुते विष्णोः सर्गप्रतिविसर्गयोः। पुरुषः तस्य बुद्धिसामर्थ्यम् असामर्थ्यं भोजने च असामर्थ्यं संकल्पः यत् विष्णोः सर्गप्रतिविसर्गयोः त्रिनेतान् बुद्धिसामर्थ्यम् अर्थात ज्ञानं, सामर्थ्यं क्रिया और भोक्तृत्वं, संकल्पः ज्ञातृत्वं, ज्ञानेच्छा क्रिया इत्यादि सामर्थ्यं पुरुषस्य पुंसः करोति।
त्रीनेतान् संहतान् सृष्टो विहतान् प्रतिसंचरी। सृष्टिकाले एतेषां सृष्टिर्भवति और संहार काले प्रलय काले एतेषां ये पुरा संहार काले विनष्टाः ज्ञानिच्छा क्रिया यद्वा पुंसः बुद्धि सामर्थ्यम सामर्थ्यम वा भोजनादौ यत् संकल्पादिकं यद् भवति तत् सर्वं संहार प्रलय काले यत् विहतम आसीत् अर्थात लीनम आसीत् तदिदानीं पुनः सृज्यते। दधाति स्वेन रूपेण गुणो मणिगणानिव स्थितौ च कुरुते रक्षां तेषां कार्य समीक्षणात्। तो दधाति स्वेन रूपेण दधाति गुणो मणिगणानिव, गुणः सत्वरजतम इत्यादि गुणान् गुणानां यथा सूत्रे मणयः सुदर्शन जी ये आगतः सतीशा महाभागा, सतीशा जी नहीं केवी कृष्णन जी कृष्णन जी नारायण अस्य अव्यक्त 35तमः श्लोकः हिन्द्यां कथम् अनुदितम् इति श्राव्यताम्। 35तमः यथा शास्त्रार्थभूतौ तृतीय अध्याय ना यथा शास्त्रार्थभूतौ तो फल साधन संश्रयात्। जब फल साधन का आश्रय लेकर वे शास्त्र का अर्थ बनकर अवतरित होते हैं तब वही सुदर्शन फल प्रसव का सामर्थ्य बनकर क्रिया अव्यक्त पुरुषोद्योग संयोजन विधिक्रमं काले दधाति सर्गादो विपर्यासं च संगृतौ। विषमे परिणामे चतुश्चंद्र तृतीय अध्यायस्य चतुश्चत्वारिंशत्तमः चतुस्त्रिंशत्तमः अव्यक्त पुरुषोद्योग अव्यक्त पुरुषोद्योग संयोजन विधि क्रमम काले दधाति सर्गादो विपर्यासं च संकृतो। वह संकल्प अव्यक्त पुरुष एवं उद्योग इन तीनों के परस्पर संयोजन के जिस विधि क्रम को सृष्टि के आदि काल में धारण करता है उसी को संहार काल में वियुक्त कर देता है। अच्छा, पुंसश्च बुद्धि सामर्थ्यम पुंसश्च बुद्धि सामर्थ्यम असामर्थ्यं च भोजने संकल्प कुरुते विष्णोः सर्ग प्रति विसर्गयोः। विष्णु का वह संकल्प सर्ग काल में पुरुष के भोग को बुद्धि का सामर्थ्य प्रदान करता है तथा प्रलय काल में उस सामर्थ्य को हटा लेता है। त्रीनेतान् संगतान् दृष्टौ विहतान् प्रतिसंचरे दधाति स्वेन रूपेण गुणो मणिगणानिव। एतान् त्रीन् अर्थात बुद्धि सामर्थ्यम असामर्थ्यम यद् भोजनादिकं वर्तते एतान् सृष्टौ यत् संहतं सृष्टिकाले यत् संहतान् सृष्टौ विहतान् प्रतिसंचरे विहतान् प्रतिसंचरः संहारः। त्रीनेतान् संगतान् सृष्टौ स्वेन रूपेण दधाति। कथं दधाति? मणिगणानिव त्रीणि गुणान् दधाति मणिगणानिव। सूत गुणो मणिगणानिव। मणि यथा मणिः मणयः सूत्रेण नद्धाः भवन्ति तद्वद् एतान् प्रतिसंचरे दधाति। एवमेव स्थितौ च कुरुते रक्षां तेषां कार्यसमीक्षणात्। तेषां गुणानां कार्यस्य समीक्षणात् गुणानां कार्यस्य समीक्षणात् रक्षां ददाति पालनं करोति। सर्वत्र व्याहतत्वं यत् तत् सुदर्शन लक्षणम। तो एषु सृष्टि स्थिति पालन संहारादि कृत्येषु यत् सर्वत्र अप्रति अव्याहतत्वम् अर्थात यस्य ऐश्वर्यम् अप्रतिहतम् ऐश्वर्यं यद् भवति तद् भवति सुदर्शन लक्षणम्।
एतावता भगवतः सुदर्शनं परब्रह्मात्मनः नारायणशब्दवाच्यस्य ब्रह्मणः सुदर्शनम् इति नाम कथं भवति? तत्र सु इति उपसर्गस्य दर्शनं प्रेक्षा इत्यादि ईक्षणा इत्यादि दर्शनपरस्य आहत्य सुदर्शनम् इति नाम भवति। सुदर्शनस्य शक्तीनां वर्णनं जातं। तदनन्तरं क्रिया भूति इति अनयोः अन्योन्य प्रेर्य प्रेरकत्व संबंधः भूति विभूति इति शक्तेः अव्यक्तकाल पुं भावात् त्रैविध्यं प्रोक्तम्। अत्र त्रैविध्यं दधाति स्वेन स्थितौ च कुरुते रक्षां त्रीनेतान् संगतान् सृष्टो। त्रीन् नाम अव्यक्तकाल पुं इति शक्तीन् सृष्टि इत्यादिषु सृष्टिकाले प्रविलापयति स्वस्मिन्, ततः संचरेत् पुनः तान् प्रसारयति उत्पादयति और अन्यथा अन्य समये तेषां दधाति स्वेन रूपेण स्वमहिम्नि अवस्थितः यदानीं सृष्ट्यादि नैरपेक्षेण तटस्थ लक्षणया यदानीं स्वयं अवतिष्ठते तदानीं सूत्रे मणिवत् एतान् धारयति दधाति। क्रियाशक्तेः वैविध्येन सर्वभावानुयायित्वम्। क्रियाशक्तेः वैविध्यम एतावता यत् येषु सर्वेषु कृत्येषु सर्वत्र अव्याहतत्वं यद् भवति, अव्याहत अप्रतिहता अविरुद्ध अनिरुद्धाया गतिर्भवति, तस्य नाम भवति सुदर्शनं, तस्य लक्षणं भवति सुदर्शनं। सुदर्शन पदस्य इति आहत्य सर्वान्ते सुदर्शन परत्वम् एतावता यत् मीमांसितं शक्तीनां द्वैविध्यम् और तस्य अपराया भूतिशक्तेः त्रैविध्यम् और एषां त्रिस्रीणां शक्तीनां पुनः अवान्तरभेदाः और शक्तिमतः कथं स्थितिः कथं भवति तदनुत्य तत्र यस्य शक्तिषु यस्य अव्याहत गतिः भवति प्रवृत्तिषु तस्य नाम सुदर्शनम्। क्रियाशक्तेः वैविध्येन सर्वभावानुयायित्वम्। इदानीं क्रियाशक्तिः बहुप्रकारा बहुरूपा भवति, अतएव सर्वभावेषु क्रियाशक्तिः अनुगच्छति, सर्वभावान् अनुगच्छति, व्याप्नोति इति यावत् अस्य अर्थः। सोऽयं सुदर्शनं नाम संकल्पस्पन्दनात्मकः विभज्य बहुधा रूपं भावे भावेव तिष्ठते। तो एतावता यत् अव्याहतत्वं सर्वत्र एषु स्थितिषु यत् अप्रतिहतत्वम् अव्याहतत्वं यत् सुदर्शनलक्षणं प्रोक्तं स एव सुदर्शनः स्पन्दनात्मकः संकल्पः। इदानीं सुदर्शनः संवित् इत्यस्य पर्यायः इति ऊहनीयम्। विज्ञानः विज्ञानरूप सुदर्शनं स्पन्दनात्मकः संकल्पः भवति। यद्वा संकल्पः स्पन्दनात्मकः, ये संकल्पस्य यत् स्पन्दनं भवति, संकल्पः भवति ये अंतःकरणे यत् वृत्ति उदयः भवति, अंतःकरणे वृत्तीनाम् उदय एव संकल्पस्य स्पन्दनं। तो तादृश तत् वृत्तीनां उदय समकालिकस्पन्दनं यद्भवति तस्यैव नाम सुदर्शनं। विभज्य बहुधा रूपं, तो सर्वव्यापकत्वं सुदर्शनस्य कथं साधितं? विभज्य बहुधा रूपं भावे भावे अवतिष्ठति। यं यं भावं गृह्णाति, यं यं भावयति, यत् अस्य भाव यं यं भावं विभर्ति तम अवतिष्ठते आत्मानं बहुधा विभज्य। अग्निर्यथैको यो यो यां यां तनुं भक्त यो यो यां यां तनुं भक्त। अत्र प्रसंगः अत्र ईदृशः प्रसंगः नास्ति। अत्र भवति अग्निर्यथैको भुवनं प्रविश्य रूपं रूपं प्रतिरूपो बभूव। यथा अग्निः सर्वव्यापकः, अग्निः अरणिमन्थनादिभिः या अग्निः उत्पाद्यते, अग्निः सर्वव्यापकत्वम् अग्निः, किन्तु अरणिमन्थने उत्पाद्यते। तद्वत्
अग्निः यथैको भुवनं प्रविष्ट चतुर्षु भुवनेषु वैश्वानराग्निः चतुर्दश भुवनेषु प्रविष्टः रूपम रूपम प्रतिरूपो बभूव प्रतिरूपो बहिश्च। तो सर्वरूपम विभत् तद्वत् सुदर्शनम भागवत रीत्या भागवतस्य 12 स्कंदे सुदर्शनम तेजस्तत्वं भवति। अपाम तत्त्वं दरवरः कौमुदिकी पृथ्वी तत्त्वम् अपाम तत्त्वं दरवरः सुदर्शनम भवति तेजस्तत्त्वम्। अविद्या काम कर्म अविद्या कर्ममयः इषुः इति आयुधानां भगवता आयुधानां निदानं तत्र वर्तते 12वें स्कन्धे श्रीमद्भागवते। तत्र सुदर्शनं तेजस्तत्त्वं वर्तते। तो यथा अग्निः अत्र संकल्पः स्पन्दनात् संकल्पः स्पन्दनात्मकः संकल्पः सुदर्शनं स यं यं भावं बिभर्ति तं तं भावं अवतिष्ठते तं तं भावं व्याप्नोति। तत्र यथा उपनिषत्सु अग्निर्यथैको भुवनं प्रविष्टः रूपम रूपम प्रतिरूपो बभूव बहिश्च। वैविध्य प्रवंचनम स्पष्टं जातं क्रियाशक्तिः सर्वभावानुयायित्वं क्रियाशक्ति रूपिणः सुदर्शनस्य कथं भवति। वैविध्य प्रवंचनम व्याप्तिं सुदर्शनस्येमां रोच्यमानं मया शृणु यद्ज्ञात्वा पुरुषो लोके कृतकृत्यत्वमश्नुते। केवलम् 39तमे श्लोके दिङ्मात्रं प्रपत्तं दत्तं। तत्र केवलं संकेतमात्रं कृतं यत् स भावे भावे वतिष्ठते। किन्तु कथमेतत् इति अग्रिमे वक्ष्यति। षाड्गुण्यं यत् परं ब्रह्म यागतिर्योगिनां परा नारायणः स विश्वात्मा भावा भावमिदं जगत्। पुरा षाड्गुण्यं यत् प्रोक्तं शक्तिः किम् आसीत् षड्गुणाः ज्ञानं क्रिया षाड्गुण्यं ज्ञाने सर्वे सर्वपि पंचानां ज्ञाने अंतर्भावः भवति। पंचानां ज्ञाने अंतर्भावः भवति। तो पंचाः सन्ति ज्ञानं क्रिया क्रिया ज्ञानं ज्ञानं क्रिया किमस्ति ज्ञानं क्रिया स्वातंत्र स्फुरद निमिषोन्मेष। हाँ एक और मन स्थावनीय षाड्गुण्यं यत् प्रोक्तं षड्गुणाः ज्ञान स्वरूपत्वं ज्ञान स्वरूपं ज्ञानं ज्ञानं शक्तिः ऐश्वर्यं बल वीर्य तेजः तेजः। अस्य संग्रह श्लोकः यदि कश्चित् निर्मीयेत तर्हि अधिगतौ सौकर्यं भविष्यति। प्रेषयामि वा प्रेषयामि संग्रह श्लोकं प्रेषयामि। ज्ञानं शक्तिश्च ऐश्वर्यं बलवीर्येण संयुतं तेजः तेजः षष्ठः भगवतः षाड्गुण्यं परिकीर्तितम्। त्रैविध्यं यद् भवति निष्कले षाड्गुण्यं यत् परं ब्रह्म या गतिर्योगिनां परा नारायणः सविश्वात्मा भावाभावमिदं जगत्। यस् षड्गुण्या ज्ञान क्रिया ऐश्वर्य वीर्य तेजः अन्यत् किमासीत् स्वातन्त्र्यं तेजः इत्यादि षड्गुणोपेतः ओजः न वीर्यं शक्तिः इत्यादि षड्गुणोपेतः भगवान् बलम् ऐश्वर्यं बलं वीर्यं तेजः ज्ञानम्।
तेभ्यः उपेतः या योगिनां परागतिः परं ब्रह्म नारायणः स विश्वात्मा भावाभाव भावाभाव भावम् इदं जगत्। स भगवान नारायणः विश्वात्मा और जगदाकार भावाकार यदानीं जगत सृष्टि इत्यादि काले जगद्रूपः भगवतः सहस्रनामसु प्रथमं नाम विश्वं वर्तते। विश्वं विश्वं विष्णुर्वषट्कारः सर्वादो विश्वं। भावे भावदशायां विश्वाकृतिः अभावदशायां विश्वातीतः। इदं जगत् निष्कलेन स्वरूपेण यदा प्राप्य नियच्छति सदा सत्ता ही या तस्य जगन्निर्माण शक्तिका। निष्कलेन स्वरूपेण यदा तत् विश्वोत्तीर्ण निष्कल स्वरूपेण यदा प्राप्य नियच्छति सदा सत्ता ही या तस्य जगन्निर्माण शक्तिका। यदा तस्य या सदा सत्ता, अत्र सत्ता इति सदा सत्ता इति अत्र त्रैकाल्य बाध्यत्वाभावेः सत् इति पदं न स्वीकृतम्। सत्ता अन्यथा सत्ता नाम भवति त्रैकालिक बाध्यत्वाभावः। तो सदा यत् प्रोक्तं सदा इति पदेन अत्र सत्ता इति नाम तस्य सत्ता अर्थात् असत् प्रतियोगित्वम्। असत् प्रतियोगित्व भावः यत् सदा भवति अन्यत्र पाठान्तरे सदसत्ता ही आप्रोक्ता। यतो हि भावाभाव इत्यनेन सदा सदसत्ता इत्यस्य सुसंगतिः लगति। सत् असत् सदासत् सत् असत् जनादिमत् परब्रह्म न सतन् न सत् न सतन् न सन् नासन् उच्यते। असन्नासत् उच्यते। अनादिमत् परब्रह्मणः विपेक्षया सदसत्ता सदसत्ता सत्ता असत्ता च पुरा यतो हि सहि विश्वात्मा भावाभावमिदं जगत् इत्यादिभिः अस्य संगतिः सुष्ठुतया विद्यते। सदसत्ता ही या तस्य जगन्निर्माण शक्तिका। तस्य जगन्निर्माण शक्तिः या लक्ष्मी अहंता रूपी परमात्मनः अहंता रूपी या सर्वभावात्मिका शक्तिः सा लक्ष्मी। अत्र पुरा अहंता इति अनुस्वारः न आसीत्। भवता स्मर्यते? परहता अत्र परहन्ता इति पराहन्ता इति इह अपि तस्यैव निवृत्तिः जाता। सर्वभावात्मिका लक्ष्मीर अहंता परमात्मिका। सदसत्ता भगवतः सदसत्ता या जगन्निर्माण शक्तिः भवति। सर्वभावात्मिका या शक्तिः अर्थात निर्मिते जगति या सर्वात्मकत्वेन सर्वभावात्मतया या अवस्थिताः सा लक्ष्मी परमात्मनः अहंता। अहंता लक्ष्मी परमात्मनः अहंता अहंता भवति पूर्णाहंता स्वरूपिणी। लक्ष्मीरहंता परमात्मनः तद्धर्मधर्मिणी देवी भूत्वा सर्वमिदं जगत्। सा एव लक्ष्मी धर्मधर्मिणी इति रूपेण द्विधा स्वात्मानं विभज्य संपूर्णं जगतीं व्याप्नोति। यथा जगदाकारेण सा स्फुरति। निष्कलेन स्वरूपेण सापि तद्वद नियच्छति। तदीयैका कला भूतिर्जगद्भवन संहिता संहिता व्यापारो वास्तवस्तत्र जगन्नियम नियमनात्मकः निष्कलाया क्रिया शक्तिर्लक्ष्म्याः सौदर्शनी कला। तो ये लक्ष्म्याः या एका कला भवति किं नाम सौदर्शनी कला। सुदर्शन रूपिणी या कला तस्याः लक्ष्म्याः भवति। सा कला कीदृशी वर्तते? भूतिः जगद्भवन संहिता। जगद्भवन जगतः संभवः यस्मात् भवन जगत रूपी जगतः भवन कर्तृत्वम् अस्याः इति जगद्भवनं। तादृशी जगद्भवन संहिता या भूतिः वर्तते सा कला एका कला किं भवति? सौदर्शिनी कला। सा कीदृशी सा सौदर्शिनी कला?
व्यापारो वास्तवस्तत्र जगत् नियमनात्मकः तस्याः सौदर्शिन्याः कलायाः व्यापारः जगतः नियमकत्वम् सुदर्शनं भवति सूर्यस्य भगवतः पर्यायः सूर्य एव कालादि विभागस्य अधिष्ठाता भवति कथं दिवाकर जी कालादि विभागः सूर्येण एव भवति याज्ञवल्क्य उपस्थानं भवति 12मे स्कन्धे सर्वप्राणिनां हृदये भयम् उदीरयन् नटति एवं भिया किं भवति भीषास्मात् वातः भवति इत्यादि सूर्यः भीषास्मादग्निश्चेन्द्रश्च एवं नियच्छति नियमनं करोति जगद्भवन संज्ञिका व्यापारो वास्तवस्तत्र जगन्नियमनात्मकः जगतः कालादि व्यापकत्वात् भगवान् सुदर्शनः यद्वा सा लक्ष्म्याः एका सौदर्शिनी नाम कला किं करोति जगतीं नियमयति सा निष्कला या क्रियाशक्तिः सा निष्कला क्रियाशक्तिः लक्ष्म्याः सौदर्शिनी कला इति नामधेया भवति भजेते तौ यदा रूपं मनु नयननन्दनं रक्षाये जगतामीशौ चक्रपदमे तदा क्रिया इदानीम् अस्य हिन्द्याम् अनुवादः पठ्यतां भजेते तौ यदा रूपं मनो नयननन्दनं रक्षाये जगतामीशो चक्रपद्मे तदा क्रिया जब दोनों ईश्वर और उनकी शक्ति जगत की रक्षा के लिए मनो के रूप धारण करते हैं तब चक्र और पद्म उनकी क्रिया के रूप में अवतरित होते हैं चक्राकृति भवति सा या सौदर्शिनी क्रिया भवति सा सौदर्शिनी क्रिया भवति चक्ररूपेण परिणमति ये सशंक चक्रम सकिरीट कुंडलम इत्यादि विष्णोः ध्यान श्लोके पठ्यते पद्मं हस्ते पद्मं भवति तदा क्रिया जगतामीशौ तदा चक्रपद्म रूपेण सा क्रियाशक्तिः लक्ष्म्यः क्रियाशक्तिः एवं रूपं गृह्णाति रूपं स्वीकरोति मनोनयन नन्दनं चक्रमतीव मनोहरं भवति चक्रं पद्मं तु भवत्येव आह्लादकरं चित्तप्रसादकत्वं पद्मस्य कमलस्य प्रसिद्धं रक्षोपकरणं देवौ तौ यावदिच्छतः शङ्खशार्ङ्गादिरूपेण तावत् सुदर्शनम् तो अस्य मते ऐरबुद्धमते रक्षायाः उपकरणं देवौ ये चक्र पद्म शंख शार्ङ्ग इत्यादि रूपेण यत्किमपि रूपं गृह्णाति तत् सुदर्शनम् एव मुख्यतः भवति अर्थात सुदर्शनस्य एव मुख्य आयुध रूपत्वं प्रोक्तम् प्रकाशाहलादपातैर्यत् विश्वोपचिकीर्षतः विश्वस्य उपचिकीर्षतः सूर्येन्दुवह्निरूपेण तदा चक्रं सुदर्शनम् प्रकाशाहलादपातैर्यत् विश्वस्य यदि उपकारम् इच्छति कथम् इच्छति प्रतापाहलादपातैः प्रतापेन ये शीतादि निवारणाय यत् प्रतापः भवति यद्वा प्रकाशः अंधकारादि अपसारणाय प्रकाशरूपः पाठभेदे प्रतापः प्रतापाहलादपातैर्यद् विश्वस्य उपचिकीर्षतः ये शांग यद्वा चक्रपद्म इत्यादि चक्रपद्मं सूर्येन्दुवह्निरूपेण सूर्यरूपेण प्रकाशः आह्लादरूपेण इंदुः और लादपातैर्यद् विश्वस्य उपचिकीर्षतः सूर्य इंदुवह्निरूपेण
तदा चक्रम सुदर्शनम, तदानीं चक्रम सुदर्शनम इति नामधेयः भवति। देवदैत्यादिकान् भावान् यदा तौ भजतः स्वयं तत्तदस्त्रमयी देवी तदा सौदर्शनी क्रिया। यदा देव दानव इत्यादि एतावता सुदर्शनम् अत्र देव उभे किं प्राजापत्ये संज्ञेतिरे देवानां दानवानां च उत्पत्तेः पूर्वं सुदर्शनं चक्रं यथावत् भवति। देव दैत्यादिकान् भावान् यदा तौ भजतः स्वयं स्वयं देवभावं स्वयं च दैत्यादि भावान् भजते तत्तदस्त्रमयी देवी तदा सौदर्शनी क्रिया। तदानीं सा देवी सुदर्शन रूपिणी क्रिया सा अस्त्रमयी देवी का देवी क्रियाशक्ति लक्ष्मी इति नामधेया। तदानीं सौदर्शनी क्रिया सा क्रियारूपिणी देवी सुदर्शन नामधेया भवति। अस्य 49तमस्य हिन्द्यां व्याख्यां पठ्यते, हिंदी व्याख्यां पठ्यते। सौदर्शनी क्रिया देवदैत्यादिकान् भावान् यदा तो भजत स्वयं तत्तदस्त्रमयी देवी तदा सौदर्शनी क्रिया। जब वे दोनों देव तथा दैत्यादि भाव में अवतरित होते हैं तब वही सुदर्शन में रहने वाली क्रिया तत्तद अस्त्रमयी बन जाती है। अस्य टीका केन कृतं हिंदी टीका कर्तुः उल्लेखः वर्तते भवतां पुस्तके वर्तते edited and translated by Dr. Sudhakar Malviya। अच्छा, ये डॉक्टर सुधाकर मालवीय प्रगल्भा प्रौढ़ा विद्वांसः PhD साहित्य बनारस यूनिवर्सिटी जी। एडिटेड तदा विष्णुकाराय ये सा सौदर्शिनी क्रिया यदानीं भवति देवदैत्यादिकान् भावान् यदानीं भजति तदा विश्वोपकाराय शास्त्रं नानाफलाश्रयं कुरुतः सा क्रिया तत्र शासनं हृदये स्थितम्। यत् जगन्नियामकत्वं पुरा प्रोक्तं तत् कथं भवति शास्त्रादिद्वारेण, यतोहि जगतः नियामकं शास्त्रेणैव भवति। शास्त्रयोनित्वात् शासनं भवति हृदयस्थितं। विश्वोपकाराय शास्त्रं नानाफलाश्रयं शास्त्रं कुरुतः सा क्रिया या सौदर्शिनी क्रिया अस्त्रमयी देवी च तत्र शासनं हृदये स्थितं। तत्र शासनम् अर्थात शास्त्रस्य विश्वोपकाराय शास्त्रान् विरचय्य तदनन्तरं तस्य शास्त्रस्य किं सारं यद्वा कार्याकार्य विवेकः यत् हृदये स्फुरति तया रीत्या कुरुत् सा क्रिया। तदानीं सा क्रिया इति हृदये स्थितं शासनं भवति। आदौ शस्त्रं कथं भवति इति प्रोक्तं, तदनन्तरं शास्त्रम् अपि देवी एव, क्रियाशक्तिः लक्ष्मी एव शास्त्राग्नि। यदा विश्वोपकाराय शास्त्रं नानाफलाश्रयं कुरुत यदा तौ भवतः शास्त्रं विश्वोपकृते विभुः तदा सा शास्त्रतात्पर्यं क्रिया सौदर्शनी कला। यदा तौ अर्थात किं शक्तिः यदा तौ नाम तौ चक्रपद में यदानीं तौ भवतः शास्त्रं विश्वोपकृतये विभोः षष्ट्यन्तं विभोः तौ शास्त्रं विश्वोपकृतये भवतः तदा सा विभोः इति षष्ठी श्लिष्टतरः विभोः विसर्ग षष्ठी अनेन अस्य किं पदसंगति सुष्ठुतया लभ्यते। तदा सा शास्त्रतात्पर्यं क्रिया सौदर्शिनी कला। या सौदर्शिनी कला पुरा यत् प्रोक्तं यत् लक्ष्मी एव क्रियारूपेण क्रियाशक्तिः भगवता निष्कलात्मिका लक्ष्मी एव सौदर्शिनी कला भवति। तस्याः व्यापारश्च किं भवति जगन्नियामकत्वं जगत् नियमनं तस्य भवति। तो जगन्नियमनं भवति शास्त्रमुखेन भवति।
सज्जनावन खल निग्रह इति भवति। सज्जना भवन्ति येषां हृदये शास्त्रानुकूलं येषां हृदये शास्त्रानुकूलं यत् येषां हृदये भावाः भवन्ति, असुराः शास्त्रप्रतिकूलाः भवन्ति, तेषां निग्रहाय शस्त्रम् और सज्जनानाम् उपकाराय शास्त्रम्। तदा तौ भवतः शास्त्रं विश्वोपकृतये विभुः तदा सा शास्त्र तात्पर्यं क्रिया सौदर्शनी कला। शास्त्र तात्पर्यस्य या क्रिया भवति तस्य नाम सौदर्शनी कला भवति। शास्त्राधिकारिणो नाम इदानीं शास्त्रे के अधिकृताः? शास्त्राधिकारिणो नाम तदा यौ पितरौ ध्रुवौ अधिकारस्तदा येषां क्रियाशक्तिः सुदर्शनम्। ये सुदर्शनम एव क्रियाशक्तिः और सा क्रियाशक्तिः सुदर्शन रूपिणी क्रियाशक्तिः शास्त्राधिकारिणौ नाम तदा तौ पितरौ ध्रुवौ। अर्थात शास्त्र से ये अधिक तौ, ऐसे हिंदी किम भवति? जब वे दोनों किसी शास्त्राधिकारी के निश्चित रूप से पिता बनकर आते हैं, तब वह सुदर्शन ही क्रियाशक्ति के रूप में उनका पितरौ माता च पिता च पितरौ ध्रुवौ अधिकारस्तदा तेषां क्रियाशक्तिः। तदानीम् एतेषां यत् अधिकारः भवति शास्त्रे तस्य नाम, तेषां या क्रियाशक्तिः भवति तस्य क्रियाशक्तेरविधानं भवति सुदर्शनम्। यदा शास्त्रार्थभूतौ तौ फलसाधन संशयात् फलप्रसव सामर्थ्यं क्रिया तत्र सुदर्शनम्। शास्त्ररूपत्वं, शास्त्रार्थरूपत्वं, शास्त्रतात्पर्यं, शास्त्रतात्पर्यरूपत्वं, शास्त्राधिकाररूपत्वं, तदनन्तरं भवति शास्त्र अर्थरूपत्वम्। इस शास्त्रे सुदर्शनी कला या भवति सौदर्शनी कला सा कथम अस्त्रमयी तु भवति एव। दैत्यादिकान् भावान् तद् विश्वोपकाराय शास्त्रं शास्त्ररूपं भवति, फलदा भवति। शास्त्ररूपं भवति नानाफलाश्रयं, नानाविधशास्त्रस्य अध्ययनं, शास्त्रोक्तस्य अनुष्ठानजन्यं यत् फलं भवति तस्य आश्रयः शास्त्रमेव तावत्। कुरुतः सा क्रिया तत्र शासनं हृदय तदा तो भवतः शास्त्रं विश्व शास्त्रार्थ तात्पर्यम्। एकं तु शास्त्रं, द्वितीयं शास्त्र तात्पर्यं, तृतीयं शास्त्राधिकारिणः, चतुर्थः शास्त्राधिकारिणः शास्त्राधिकारः, चतुर्थः और शास्त्रार्थः पंचमः। शास्त्रार्थः तो शास्त्राधिकारी शास्त्र रूप शास्त्रम, शास्त्र शासनम, शास्त्र तात्पर्यम, शास्त्राधिकारिणः शास्त्राधिकारः, शास्त्राधिकारिणः शास्त्राधिकारः और शास्त्र अर्थभूतः। शास्त्रार्थभूतः फल साधन संशयात्। शास्त्रार्थः भवति शास्त्रे कर्मसु तात्पर्यम्, उपासनायां तात्पर्यम्, ज्ञाने वा तात्पर्यम्, कर्मोपास्ति समुच्चये वा तात्पर्यम्, कर्म ज्ञाने वा तात्पर्यम्, कर्म ज्ञान उपासना कर्म ज्ञानानां समुच्चये वा तात्पर्यम्। तत् शास्त्रार्थः शास्त्रार्थभूतं यत् भवति क्रियाशक्तिः सुदर्शन फलसाधन संशयात् फलप्रसव सामर्थ्यं क्रिया तत्र सुदर्शनम्। फलस्य प्रसव सामर्थ्यं या क्रिया भवति तत्र सुदर्शनम्, तस्यापि सुदर्शनम् इति नाम। तो एतावता यत् व्याख्यातं पुरुषार्थास्तु चत्वारो यदा तौ भवतः स्वयं आत्मतर्पण सामर्थ्यं तदा चक्रं सुदर्शनम्। चतुर्षु धर्मार्थ काम मोक्ष इति चतुर्विधानां पुरुषार्थानां यदा पुरुषार्थादि रूपेण यदानीं स्वयं यत् बिभर्ति आत्मतर्पण सामर्थ्यम्। आपूर्यमाणमचल प्रतिष्ठं समुद्रमापः प्रविशन्ति यद्वत् तद्वत् कामाः यद् प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी। आत्मतर्पण सामर्थ्यम् अर्थात पुरुषार्थानां चतुर्णां पुरुषार्थानां यदानीं स्वयं पुरुषार्थाकृतिः भवति और स्वयं स्वात्मानं तेभ्यः धर्मार्थ काम मोक्षेभ्यः स्वात्मानं अर्पयति
यद्वा स्वात्मतर्पण सामर्थ्यं यदानीमस्य जन्यते तस्य नाम सुदर्शनम्। यदा मंत्रमयीं रक्षां भजते जगतां हिते मंत्र यंत्रमयी देवी क्रियाशक्तिस्तदा तु इयं सुदर्शन तदा इयं नाम चक्रम सुदर्शनम्। यदा मंत्रमयीं रक्षां भजतो जगतां हिते मंत्रमयी रक्षा भवति और मंत्र यंत्रमयी देवी क्रियाशक्तिः तदा सुदर्शनम्। सा क्रियाशक्तिः सुदर्शनम् यद्वा सा कला सौदर्शिनी कला। मंत्रमयी रक्षा ये श्रीमद्भागवतस्य वर्तते। नारायण अस्त्र मंत्रं जप्त्वा नारायण सुदर्शन अस्त्र मंत्रं नियुज्य और किं भवति अग्रे किं भवति मंत्रमयी रक्षा कथं भवति किञ्चित् गीयते राम महाभाग मंत्रमयी रक्षा हरिर्विदध्यान् मम सर्वरक्षाम् इत्यादि। ये तो गोपुच्छेन बालमुकुन्दस्य रक्षा भवति किन्तु मंत्रमयी रक्षा हरिर्विदध्यान् मम संरक्षा यद्वा नारायणवर्म रीत्यापि भवति। नारायणवर्म इत्यादि नारायण हरिर्विदध्यान् मम संरक्षां न्यस्ताङ्घ्रिपर्वः पतगस्य पृष्ठे एक मंत्रमयी एक कवचमयी रक्षा भवति। मंत्रमयी रक्षा भवति नारायणाष्टाक्षर मंत्रस्य अन्ते सहस्रारोहं फट् इति सुदर्शन मंत्रं जप्त्वा स्थाने ऋषिकेश तव प्रकीर्त्या जगत् प्रेरिष्यति अनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति सिद्धसंघाः। पुनः नारायणाष्टाक्षरं तदग्रे सहस्रारोहं फट् इति मंत्रं जप्त्वा मंत्रमयी रक्षा भवति। तो जगतां हिते जगतां हिताय जगतां हितार्थं यत् मंत्रमयी रक्षां भवति भजतोः जगतां ये भगवत्पारायणाः सन्ति तेषां हिताय या मंत्रमयी रक्षा भवति और मंत्र यंत्रमयी देवी एकस्तु मंत्र तदनुरूपं यंत्रं भवति। षट्कोणं मंत्रं भवति। षट्कोणे सहस्रारोहं फट् इति षडर मध्ये यत् लिख्यते षडार मंत्रं ये वेदेपि अस्य वाम सूक्ते अस्य षडर मंत्रस्य षडराहुरर्पितम् इति अस्य बहु महत्त्वं विद्यते। तो तत्र मंत्रमयी यंत्रमयी यदानीं रक्षा भवति भगवत रक्षिष्यसि इति विश्वासः षड्विधा शरणागति। शरणागति कतिविधा भवति अनुकूलस्य संकल्पः प्रतिकूलस्य वर्जनम् एकः अपरः वर्तते गोतृत्ववर्णे यथा तथा रक्षिष्यसि इति विश्वासः षड्विधा शरणागति। ये षड्विधा या रक्षिष्यति इति विश्वासः यद्भवति सः मंत्र यंत्रमयी देवी यदा क्रियाशक्तिः तदा सौदर्शनी कला भवति। तत् पुरा प्रोक्तं यत् संविदात्मकत्वात् केवलं कार्येभ्यः एव ज्ञायते साक्षात् प्रत्यक्षं न भवति। वैश्व्य रूपस्य संक्षेपः क्रियाशक्तेः प्रदर्शितः सुदर्शनात्मिकायाः यास्ते किं भूय श्रोतुमिच्छसि। भगवान् अहिर्वज्ञः दुर्वाससं पृच्छति कि क्रियाशक्ति संबंधी विश्वरूपस्य संक्षेपः मया दर्शितः तत्तु सुदर्शनात्मकम् एव। सुदर्शनात्मिकायाः क्रियाशक्तेः विश्वरूपं जगदाकारत्वं मया एतावता दर्शितः। अन्यत् अग्रे किं इच्छसि इति भगवान् अहिर्बुधनः नारदं पृच्छति इति श्री पांचरात्रि तंत्ररहस्ये हरिबुधन संहितायां क्रियाशक्तेर्वैश्व्यरूप प्रदर्शनं नाम तृतीयोऽध्यायः। पृथ्वीसञ्चर वर्णनं नाम द्वितीयः। नारदः पृच्छति हे वृषकेतन हे देवदेवेश सर्वज्ञः तत् किं कारणमित्युक्तं सृष्टये यत् प्रवर्तते सुदर्शनेन तद्व्याप्तं रूपतः कार्यतोऽर्थतः विस्तरेण मम चक्ष्व जगतः कारणं परम्। हे सर्वज्ञ वृषकेतन भगवान देवदेवेश
सृष्टये यत् प्रवर्तते सृष्टये सृष्ट्यर्थम अर्थात सृष्टि समये यत् प्रवर्तते कारण सुदर्शनेन सृष्टिकाले यत् कारणं प्रवर्तते तत् सुदर्शनेन व्याप्तं रूपतः अपि व्याप्तं कार्यतोऽपि व्याप्तं अर्थतः अपि सुदर्शनेन व्याप्तम् इति यद् भवता प्रोक्तं तदहं विस्तरेण मत्कृते ज्ञाप्यताम्। अहं जगतः परमं कारणं तत् कारणविषये अहं श्रोतुमिच्छामि। जगतः परमं कारणं किं वर्तते तत् मत्कृते विस्तरेण उच्यताम्। प्राकृत प्रलय वर्णनम्। अहिर्बुद्धिनः प्रोच्यमानं मया तत्त्वं कारणस्य अवधारय तत्र तावन्निबोधेमं प्राकृतं प्रतिसञ्चरं येन कालेन सा विद्या प्रकृतिर्मूलसंज्ञिता सस्यादि सृष्टये धेनुर् अभवद् मेघरूपिणी कालेन तावता सा तु चिकीर्षे प्रतिसञ्चरे अधेनुर्नीरसा शुष्का भवत्यव्यक्तसंज्ञिता। इदानीं प्रतिसञ्चरः भवति संहारः। कारणस्य तत्त्वं मया प्रोच्यमानम् अवधारय तत्र निबोधेवं प्राकृतं प्रतिसञ्चरं। यत्त्वया प्रतिसञ्चर यत् कारणस्य विषये जगतः कारणविषये यत् प्रोक्तं तत्र प्राकृतं प्रकृति संबंधी प्राकृतं तस्य प्रतिसञ्चरम् अर्थात संहारः यद्भवति तत् मत्तः निबोध मत्तः जानीहि येन कालेन सा विद्या प्रकृतिर्मूलसंज्ञिता येन हेतुकेन सा मूल प्रकृति संज्ञिता या विद्या भवति सा यदा सस्यादि सृष्टये धेनुरभवत् मेघरूपिणी मेघादि रूपेण सा यदानीं सस्य धान्यादि पोषणार्थम उत्पत्त्यर्थम मेघरूपेण सा वर्षति सा एव मूल प्रकृति संहारे प्रलय काले समुपस्थिते सा एव चिकीर्षे प्रतिसंचरे अधेनुर्नीरसा शुष्का भवत्यव्यक्त संहिता सा एव नीरसा धेनुः धेनुवत् अव्यक्त नामनी सा शक्तिः नीरसा शुष्का च भवति प्रलय काले। सृष्टिकाले भवांसैव भोगस्वर्गापवर्गदा सैवाभावे तथा लक्ष्मी विनाशायोपजायते। ये अभावाय या लक्ष्मी जायते सा एव अत्र अभिप्रेता। अधेनुर्नीरसा शुष्का अव्यक्त संज्ञका अधेनुर्भवति। नारदः पृच्छति कालेन कियता सर्गः सा धेनु कामरूपिणी अधेनु सा भवेत् देवी यावता प्रतिसञ्चरे। यदि कारणं कस्यचित् कारणविषये कस्यचित् जिज्ञासा स्यात् चेत् सर्वादौ कार्यं व्यावृत्य यदवशिष्यते तद्भवति कारणं। कथं कार्यं व्यावृत्य यदवशिष्यते तदेव तु कारणं भविष्यति। तो कारणं यत् नारदेन पृष्टं तत् ज्ञापनाय सर्वादौ यत् कार्यजातं यत् कार्यं व्यावृत्य यदवशिष्यते तत् कारणम् इति विवक्षया सर्वादौ प्राकृत प्रतिसञ्चरम् अर्थात प्रलयं व्याख्यायते। प्रलयं ज्ञापयति। प्रलयः कीदृशं भवति इति ज्ञापयति। तो नारदः पृच्छति कालेन कियता सर्गा सा के धेनु कामरूपिण या पुरा वृद्धये मेघादि रूपेण या कामधेनु रूपिणी या पालन कर्तृशक्तिर्भवति सा एव अधेनुः अर्थात शुष्का और भवति प्रलय काले नीरसा शुष्का भवति। अव्यक्त श्रीमद्भागवते 12 स्कंदे अस्य वर्णनं वर्तते प्रलय काले। संवर्तादि संपूर्णं भूलोकं वर्षज अनावृतं शुष्क गोमयपिण्डवत् शुष्कं भवति प्रतिसञ्चरे। तो तस्य उभयोः संचर प्रतिसञ्चरयोः सर्ग और संहारयोः प्रलय
सृष्टिः प्रलयसृष्टि इत्यनयोर्मध्ये कियत् अन्तरालं वर्तते तत् कीदृशम् इति नारदः पृच्छति। हरिबुद्ध्यः भगवान् वदति यत् 18 निमेषास्तु काष्ठात्रिंशत् कला तास्तु 30 क्षणस्तेषु मुहूर्तो 12 स्मृतः ते तु 15 स्यात् तावती रात्रिरिष्यते ते 15 पक्षः स्यात् पक्षो 2 मास इष्यते संवत्सरो मानुषस्तु तैर्द्वादशभिरिष्यते काम्यः 16 काम्याब्दानां तथा मुने विद्याधेनुरधेनुश्च भवेत् कालेन तावता अधेन्वां ततस्तस्यां शीर्षे प्रतिसञ्चरे सा एव धेनुः सा एव विद्या या पुरा धेनुवत् शस्यादि सिञ्चनाय येषां शस्यादि सृष्ट्यर्थं या पुरा धेनुः आसीत् सा एव धेनुः पुनः अधेनुर्भूत्वा और शुष्कम् अधेनुः कियत् कालानन्तरं भवति इति अस्य व्याख्याने सर्वादौ कालपरिमाणं कालः कीदृशः कियन्मानं कीदृशः कालः इति वदति। चिकीर्षे प्रतिसञ्चरे सर्वस्य पृथिव्यां लयः 18 निमेषास्तु काष्ठा 18 निमेषाणाम् एका काष्ठा भवति 30 काष्ठानाम् एका कला भवति 30 कलानाम् एकः क्षणः भवति। भागवते भी काष्ठा 30 कलाः तासु 30 एका कलायाः 30 काष्ठ एकस्मिन् काष्ठायां 30 कला भवन्ति न यद्वा 30 कलानाम् एका काष्ठा भवति तास्तु 30 क्षणाः तासु 30 क्षणाः एकस्मिन् 30 क्षणाः मुहूर्तो 12 स्मृतः 30 क्षणाः 30 क्षणाः 12 मुहूर्ता 12 स्मृता ये दिवाकर जी सन्ति। जी स्वामी चरण अस्मि। कालमानं भवति 18 निमेषाः एका काष्ठा भवति 32 काष्ठानाम् एका कला भवति जी 30 काष्ठानां 30 काष्ठानाम् एका कला घटिसमः घटितुल्यः एका कला 30 कलानां क्षणः भवति इति लिखितं 30 कलानां क्षणः भवति तास्तु भास्कराचार्यस्य कालमानम् अत्र प्रदत्तं वर्तते। भास्कराचार्येण भ्रमा भवति 30 कलानाम् एकः क्षणः कथं भवति मुहूर्तो 12 स्मृतः मुहूर्तः 12 नहीं अहोरात्रे एकस्मिन् अहोरात्रे 30 मुहूर्ताः सन्ति। अहोरात्रे एकस्मिन् अहोरात्रे 30 मुहूर्ताः अच्छा भवन्ति 15 तत्र दिने एवं 15 मुहूर्ताः रात्रौ भवन्ति। अस्य किञ्चित् लिखित्वा भवता अन्वय अस्य हिन्द्यां किं वर्तते 18 निमेष की एक काष्ठा होती है और 30 घंटा की एक कला तथा 30 कला का एक क्षण एवं 12 क्षण का एक मुहूर्त कहा जाता है। 30 क्षणानां कला भवति
त्रिंशत् क्षणानाम् एका कला भवति। इदानीं अन्वये कश्चित् विभ्रमः जातः। तो जी जी। कलानाम् एकः क्षणः, 12 कलानाम् एकः, 12 कलानां मुहूर्तः, 12 कलानां मुहूर्तः भवति। 12 क्षणः मुहूर्तः मुहूर्तः त्रिंशत् 30 कला क्षणः। ते तु 15 स्यात् 15 मुहूर्त का एक दिन स्यात् तावती रात्रिरिष्यते। जी। 15 स्यात् तावती 15 मुहूर्तः दिने 15 मुहूर्ताश्च रात्रौ भवन्ति। 15 मुहूर्ताः रात्रौ। जी। अत्र ये द्वितीये लिखितं इंडिया 15 मुहूर्त का एक दिन तथा उतने ही मुहूर्त की एक रात्रि कही गई है। 15 रात दिन का एक पक्ष और 2 पक्ष का एक मास कहा गया। संवत्सरो मानसत् ईदृशो वनं 30 क्षणस्य भास्कराचार्येण 12 स्मृतः तत्र कालमानानि भागवते श्रीचरणः मया सङ्गृहीतं श्लोकः अपि मया कृतं भागवतस्य सूक्ष्मांश परमाणुरेव भुवने गौतौ च युक्ता वनुः त्रिस्तोऽपि त्रसरेणु काल इति भोः त्रिस्तस्य योगस्त्रुटिः वेदस्तच्छतकं लवस्त्रिगुणितः सः त्रिर्निमेषश्च सः त्रिस्वोऽपि क्षणकश्च पञ्चगुणकः काष्ठेति संज्ञायते। अत्र कला शब्दस्य काष्ठा 15 विदुर्लघुरिति त्रिपञ्चते नाडिका तस्याः च द्वितयं त्रिपञ्चते नाडिका नाड्याः सन्ति। मया सङ्गृहीतं तत् सङ्ग्रहश्लोकः मम मया तस्या च द्वितयं मुहूर्त इति च प्राज्ञैः सदा कथ्यते। तस्याः नाड्याः तस्याः नाड्याः द्वितीयं मुहूर्त द्विमुहूर्ते कति नाड्याः दिवाकर जी बताएंगे। जी। दिवाकर जी कहेंगे इसको। भास्कराचार्येण अत्र कालमानानां प्रतिपादनं कृतं। तेन कथितं यो अक्षणोर्निमेषस्य खराम भागः स तत्परः तच्छतभाग उक्तः त्रुटिः। तच्छतभाग उक्तः त्रुटिर्निमेषे धृतिविश्च काष्ठा तत्त्रिंशता सद्गणकी कलोक्ता। अक्षणोर्निमेषस्य य 30 अंशः स तत्परो भवति। तस्य तत्परस्य शतांशः त्रुटिर्भवति। धृतिभिश्च निमेषैर् काष्ठा भवति। मतलब 18 निमेषैर् काष्ठा भवति। तत्त्रिंशता सद्गणकी कुलोक्ता। अर्थात 30 काष्ठाभिः कला कथिता। 30 कला आर्षि घटिकाः। 30 कलानाम् एका आर्षि घटिका भवति यस्या एकस्मिन् अहोरात्रे 60 घटिकाः भवन्ति। तादृशी आर्षि घटिका 30 कलाभिर्भवति। नाडीद्वयं क्षणः स्यात्। तादृशी घटिका द्वयेन एकः क्षणो भवति। खगुणैर्दिनं च घटिका द्वयेन एकः क्षणं भवति। अत्र लिख्यते 30 क्षणाः 30 कलाः 30 कलाः एकः क्षणं भवति। अत्र त्रुटि अस्मिन् उट्टङ्कनस्य त्रुटिर्भवति। केन हेतुना न जानामि, परन्तु और अग्रे
त्रिंशत् कलाभिः एका आर्क्षी घटिका भवति, एक नाक्षत्रीय घटिका भवति। अच्छा, जी। तो क्षणम् इति कथं नाडीद्वयम्। एकस्मिन् क्षणे कति कलाः सन्ति? एकस्मिन् क्षणे भास्करराय त्रिंशत् कलाभिः एका घटिका, तो षष्टि कलाभिः एकः क्षणः। षष्टि कलाभिः एकः क्षणः। जी। अच्छा, ये अस्मिन् कश्चित् विभ्रमः जातः। जी जी। त्रिंशत् इति त्रिंशत् कलाभिः क्षणः भवति, अत्र विसङ्गति वर्तते। विसङ्गति षष्टि कलाभिः एकः क्षणः। नहीं, अत्र अग्रे कश्यति संवत्सरो मानुषस्तु तैर्द्वादशभिरिष्यते। मानुषः संवत्सरः इति पञ्चविधः संवत्सराः भवन्ति। तुलावत्सरः, परिवत्सरः, संवत्सरः, कति सन्ति? पञ्चविधाः सन्ति वर्षाणि। जी जी। तो कश्चित्, परन्तु अत्र कथनस्य अभिप्रायो अयं वर्तते यत् अस्माकं यः सौरवर्षः चान्द्रवर्षो वा स एव संवत्सरत्वेन अभिप्रेतम्। तो तास्तु 30 क्षणास्ते तु मुहूर्तो 12 स्मृतः। 12 क्षणानाम् एकः मुहूर्तः इति लिखितम् आयुर्बुद्धसंहितायाम्। श्वः अस्य विचारः भविष्यति। जी। उत्ताम काम परमार्थ सरोज षण्ड चण्ड द्वितिमुपासित षट्प्रकारां मोहद्वीपेन्द्र कदनोद्यत बोध सिंहलीला गुहां भगवतीं त्रिपुरां नमामि। अद्य अस्य वर्यस्य किं नाम अस्माभिः किम् अधीयते? नित्याषोडशिकारणवः। नित्याषोडशिकारणवः इत्यस्य यः आसीत् पूजाया अनन्तरं यत् क्रियते प्रतिदिनं सहस्रं लक्षं वा कामनाभेदेन लक्ष, त्रिलक्ष, नवलक्ष इत्यादि जपः वा क्रियते, तत् यद्वा पञ्चाङ्गपुरश्चरणं जपो होम तर्पणम् इत्यादीनां वर्तते, तेषु पुरश्चरणम् इति पदस्य मुख्यः अर्थः किं भवति इत्यस्य मीमांसा आसीत्। पुरश्चरणं किम् इति ह्यः अस्माभिः पठितम्। तदनन्तरं पूजायाः पूजा ये होमः पुरश्चर्याङ्गं होमः प्रतिदिनं स्यात्, यद्वा आहत्य तस्य दशांशं वा स्यात्। तो अत्र द्वित्रासु विकल्पेषु सत्सु मुख्यत्वं होमस्य किं भवति? यद्दिनं जप संख्या यावत् जप नियत संकल्पितं पूर्वमेव निश्चितं जपं विधाय द्वितीये अहनि तस्य दशांश होमः क्रियते। तद्दिनं किञ्चित् जपं कृत्वा तदनन्तरं होमः क्रियते। यदि प्रतिदिनं जपः नियत संख्या जपं कृत्वा तदनन्तरं होमः स्यात् चेत् बहुविलम्बः भविष्यति। मध्याह्नपर्यन्तं कदाचित् तु विलम्बः तदनन्तरं न विधीयते। प्राह्न एव होमः विधीयते। प्राह्नललिता इति वचनात् प्रातःकाले ललिता भवति। पलाशकुसुमालाभे अतः तत्र पलाशकुसुमः होमः ब्रह्मवृक्षस्य पुष्पैः यत् होमः प्रोक्तं, यदि न मिलन्ति तर्हि किं करणीयं? तत्र अस्य विकल्पः वर्तते। कुसुमैर्वापि त्रिमद्वक्तैर् यथाविधिः। पलाशकुसुम यदि न मिलति, कुसुम्भ इति कुसुम्भः किं भवति? कुसुम्भ ये भवति अशोकसदृशं किमपि। कौसुम्भ एक रक्तवस्त्रं भवति। कुसुम्भ अस्य पर्यायः भवति। देशभाषायाम् अस्य किं भवति?
ये वर्णम् अपि भवति। कौसुम्भकुसुमैः ब्रह्मवृक्षाणाम् ब्रह्मपुष्पस्य अभावे कुसुम्भकुसुमैः त्रिमधुवक्तैः यथा विधिः क्षीरमधुवाज्यम् इत्यादिभिः शर्करामधुवाज्येन वा अभ्यक्तेन होमं कुर्यात् ततो भवति विद्येयं महाविघ्नौघघातिका। त्रिमधुपदेन त्रिमधु किं क्षीरमध्वाज्यं तथा विधीयत्वेन होमेति कर्तव्यता अन्यतो ग्राह्या इति ध्वनितं। बहुदिनसाध्यजपेषु विघ्नानाम् आवश्यकत्वात् तत्परिहाराय कयाचित् संख्यया जपं संस्थाप्य तावत् दशांशं होमादिकं समाप्य पुनरविशिष्ट जपं समापयेत् इति शिष्टसम्मतो अर्थः। तो किंचित जपं कृत्वा देव्यै समर्प्य तावत् दशांश होमादिकं कृत्वा पुनः यत् अवशिष्टं जपं तदनन्तरं कुर्यात्। सोऽयं महाविघ्नौघ घातिका इत्यनेन सूचितः। श्रेयांसि बहुविघ्नानि भवन्ति अतएव विघ्नानां मृत्युः प्रशमनाय एवं विधा होमः क्रियते। होमस्य वेदी और स्थंडिल इत्यादीनाम् आकृतिः किं भवति तदग्रे वक्ष्यति। योनिकुंडे भगाकारे वर्तुले वार्धचंद्रके नवत्रिकोणकुंडे वा चतुरश्रेष्ठपत्रके योनिकुंडे भवेद् वाग्मी कामनाभेदेन होमस्य वेद्यादीनाम् आकृतिः यत्र दीयन्ते। आकृतयः कथं स्यात् आकृतयः कथं सन्तु इति निर्दिश्यते। योनिकुंडे वर्तुले तो भवेत् लक्ष्मी। यदि योनिकुंडे क्रियते योनिकुंडे त्रिकोणाकारे यद्वा योनि इति ये पद्म किं कस्य अश्वत्थ पल्लव सदृशं योनि भवति तादृशे यदि क्रियते होमः तर्हि महावाग्मी भवति। तस्मिन् होमे कृते सति तस्य वाचि वैशिष्ट्यं जन्यते। भगे सा कृष्टिरुत्तमा। यदि भगांके त्रिकोणे यदि होमः क्रियते तेन आकर्षणं भवति। वर्तुले तो भवेत् लक्ष्मी। वर्तुले होमेन लक्ष्मी अर्थात वर्तुले होमकुंडे यदि हूयते तर्हि तेन लक्ष्मी प्राप्तिर्भवति विभवः भवति। अर्धचंद्रे त्रयं भवेत्। अर्धचंद्राकृतिकुंडे होमेन सर्वं भवति। वाग्मी अपि भवति आकर्षणम् अपि भवति और लक्ष्मीवान् अपि आढ्यश्च जायते। नवत्रिकोणकुंडे तु खेचरत्वं प्रजायते। नवत्रिकोणकुंडम ये अष्टायथाशी चक्रम लिख्यते अष्टाकृतिम तस्य मध्ये नवमः त्रिकोणम तस्य मध्ये यदि तस्मिन् धूयते तेन खेचरत्वं प्रजायते। तस्य खेचरी सिद्धिः आकाशे व्यापकत्वं तस्य सिद्ध्यति। चतुरस्रे भवेत् शान्तिः। चतुरस्र विद्यां शान्तिः भवति। शांति पुष्टिः अरोगता। पद्माभे यदि पद्माकृति कुंडे क्रियते तर्हि सर्वसम्पत्तिरचिरादेव जायते। अष्टकोणे तु सुभगे समीहित फलं भवेत्। हे पार्वती अष्टकोणे हे भैरवी अष्टकोणे कुंभे समीहित फलं भवेत्। यद् अष्टकोणं प्रकृत्य तस्य मध्ये वर्तुलाकृतं कृत्वा तस्य यस्य यत् अभीप्सितं स्यात् तत् नूनं सिद्ध्यति। खातनाभिभुज कोण नाभिभुज कोण खात मेघल योन्यादिभिः सलक्षणैर्युतं कुंडमित्युच्यते। कुंडपदेन किं कुंडे किं स्यात् खातः स्यात् गह्वरं नाभिः तस्य नाभिः भवति। तस्य नाभिः गह्वरं तयोनिः भवति। खात नाभि भुज तत्र भुजा पार्श्वे किंचित् उच्छ्रितं भवति। मेखलायोन्यादिभिः योनि आदिभिः सलक्षणैर्युतं कुण्डम् इत्युच्यते। सलक्षणैः तत्र योनि वर्तुल त्रिकोण भगाकारः अष्टकोण नवकोण इत्यादि लक्षणैर्युतं तस्य नाम कुण्डं भवति। कुण्डम् अष्टविधं भवति। योनिकुंडादि भेदात् अष्टविधं तत्पूर्वं व्याख्यातम्
भगाकारम् अश्वत्थपत्राकारं हाँ योनिपुत्रं त्रिकोणमिति तयोर्भेदः। अष्टपत्रकपदे ककारः कोणनामैकदेशः। तेनाष्टपत्रमष्टकोणं चेति कुण्डद्वयपरम्। उत्तरत्र द्वयोः पार्थिक्येन फलविधिदर्शनात्। ग्रन्थान्तरे तु पञ्च षट् सप्तस्राणि कुण्डानि उपलभ्यन्ते। पंच षट सप्तास्त्राणि सप्तस्राणि अथवा कुंडानि अपि उपलभ्यन्ते। अन्यत्र ग्रंथेषु श्री विद्योपासना परे अन्यत्र ग्रंथे पंच पंच पंचास्र पंचकोणम पंचकोणम भवति, त्रिकोणम एवं पंचारम षट्कोणम सप्तकोणम इत्यादि सप्तास्राणि कुंडानि अपि उपलभ्यन्ते। त्रिकोणे मेधावी भवति इति श्रुतिमनुसृत्य वाग्मी, तत्र वाग्मी मेधावी इति एक एव अर्थः। आकृष्टिराकर्षणं श्रुतौ तु भगाङ्कं गुण्डं कृत्वा अग्निमाधाय हुत्वा वशीकरोति। भगाङ्केन वश्यं तेन भगे चाकृष्टिरिति स्मृतिः। श्रुत्यन्तरमूलिका अवसेया वर्तुले हुत्वा श्रियमतुलां प्राप्नोति इति श्रुतिं व्याचष्टे वर्तुले त्विति। अर्धचन्द्रे त्रयं वाग्मित्वम् आकर्षणं लक्ष्मीश्च। पद्माभं चतुष्पत्रमष्टपत्रं चेति द्विविधं ग्रन्थान्तरे द्विप्रकारं भवति। एकश्चतुष्पत्रान्तम् अष्टपत्रं च। पद्माभं नाम पद्माकृतिः, तो पद्माकृतिः चतुष्पद्माकृतिः, द्वितीयम् अष्टपद्माकृतिः। एवं द्विप्रकारं पद्माभं कुण्डं भवति। एतन्निर्माणप्रकारस्तेषाम् आहुतिसंख्याभेदेन परिमाणभेदः। खादनाभ्यादिलक्षणानि च ज्ञानार्णवे शारदातिलकादौ च द्रष्टव्यानि। तो कुण्डस्य मीमांसा जाता। कथं निर्मेयम् इति तस्य परिमाणं यावती सहस्र शताहुतिपर्यन्तं वितस्ति मात्रं भवति। एक सहस्राधिकानां भवति किं सपादहस्तमात्रं, चतुरङ्गलमात्रम् अपि भवति। तत्र तु आहुतिम् अनुसृत्य आहुतयः प्रास्यन्ति इत्येनम् अधिकृत्य कुण्डस्य समिधादानाधिकरणे मीमांसा। तत्र तान्त्रिकपक्षे ज्ञानार्णवे शारदातिलके च अस्य विस्तारः द्रष्टव्यः। तत्र प्रोक्तम्। इदानीं पुरश्चरणाङ्गहोमम् आश्रित्य एव गुणकामान् आह। एतावता पुरश्चरणाङ्गहोमम् पुरश्चरणं किं? तन्त्रसारे पुरश्चरणं कथं परिभाषितम्? तन्त्रसारः अस्माभिः अधीतं। तत्र पुरः नाम मन्त्रदीक्षायाः अनन्तरं चरणं यत् आचर्यते तस्य नाम पुरश्चरणम्। पुरश्चरणाङ्गहोमम् आश्रित्य एव गुणकामान् आह। मल्लिका मालती जाति पुष्पैराज्यमधुप्लुतैः हुतैर्भवति वागीशो मूकोऽपि परमेश्वरैः। अत्र पुरश्चराङ्गहोममाश्रित्य गुणकामान् आह। तत्र गुणकामान् काम्यं सिद्धान्ततस्तु भेदपुरश्चरणस्य एव काम्ये अधिकारः। विहितपुरश्चरणस्य एव काम्ये अधिकारः भवति। पुरश्चरणं केवल मन्त्रसाधनम् एव तावत् फलं भवति। पुरश्चर्याङ्गहोमस्य अष्टाङ्ग यद्वा पञ्चाङ्गसाधना अन्तर्भूतम् एतत्। तत् फलं यद् प्रोक्तं गुणकामान्, तत्र वाग्मी वागीशो मूकोऽपि वागीशी भवति, विजयी भवति, मल्लिका इत्यादिवत् यत् प्रोक्तं तत् विजयपदं परवादि। अच्छा किं भवति? मल्लिका मालती जाति पुष्पे राज्यमधुप्लुते। पुरश्चरणाङ्ग होमे आज्यहोमः मुख्यतः प्रशस्यते।
पुरा ब्रह्मवृक्षस्य वृक्षैः यत् दैनन्दिनं होमः और तदङ्गत्वेन यत् 1000 जपानन्तरं यत् होमः क्रियते तद् ब्रह्मवृक्षस्य पुष्पैर्भवति। ब्रह्मवृक्षपुष्पाणाम् अभावे, पलाशपुष्पाणाम् अभावे, कौसुम्भपुष्पाणां घृत आज्य त्रिमधु प्लुतैः तेभ्यः होमः क्रियते। तो तत्र वाग्मी इत्यादिकं तत् केवलं भङ्ग्या एवं विधा फलं भवति। एकस्तु दृष्टफलम् एव तावत्। ये वाग्मित्वम् इत्यादि यत् वश्यं विजयः तत्सर्वं दृष्टफलम् एव, किन्तु मुख्यं तु देव्याः प्रसादनं मन्त्रसिद्धिरेव तावत् फलम्। मन्त्रसिद्धिः किं भवति? मन्त्रसिद्धिलक्षणानि भवन्ति मनोरथानाम् अक्लेशता सिद्धिः। मंत्रसिद्धस्य लक्षणं तंत्रांतरे किं प्रोक्तं? मनोरथानाम् अक्लेशतः सिद्धिः। तो ये तो वाग्मित्वम और पुष्पाणि इत्यादि तत् केवलं होमस्य तत्तत् उपस्करणेभ्यः तत्तत् आज्य तत्र द्रव्यभेदेन पुष्पादिभेदेन होमस्य फलं तत्र प्रोक्तं रोचनार्थम्। तो पुरश्चर्याङ्ग होमे काम्य होमः नैवान्तर्भूतम्। विहित पुरश्चरणस्य पंचांग उपासनायाः अनन्तरं यः होमः भवति तस्य भवति पुरश्चर्याङ्ग होम इति नाम। तदनन्तरं भवति काम्येष्वधिकारः। नो चेत् तन्त्रान्तरे बहुतस्य अनिष्टं भवति इति प्रोक्तं। यः पुरश्चरणम् अकृत पुरश्चरणस्य यदि काम्ये प्रवृत्तिः निषिद्धम्। अत्र यत् प्रोक्तं हुतैर्भवति वागीशो मूकोऽपि परमेश्वरी तत् केवलम् अस्मिन् रोचनार्थम् एवं प्रोक्तं। यद्वा ब्रह्मवृक्षस्य तत्सर्वं मालती मालती जाति पुष्पैराज्यमधुप्लुतेः तत्सर्वं वैकल्पिकं भवति। यदा अद्य पूजा अस्माभिः क्रियते तो इदानीं विप्रेक्षोण अस्माभिः दुग्धेन श्रीचक्रस्य तर्पणं क्रियते। तो दुग्धाभावे यदि अस्माभिः तीर्थोदकेन गन्धोदकेन वा क्रियते तो तस्य गन्धोदकस्य फलं किं भवति? राजवश्यं गन्धोदकस्य। तीर्थोदकेन क्रियते तत्र विद्यालाभः विद्याप्राप्तिः। तो तस्य फलं यद् भवति विद्याप्राप्ति इत्यादि फलं राजवश्यम् इत्यादि फलं भवति तत् वैकल्पिकद्रव्यस्य उपयोगेन भवति। तस्य मुख्य यत् पुरश्चर्याङ्ग होमः भवति तेन सम्बन्धः नास्ति। तत् केवलं तत्तत् कामनाभेदेन तत्र न करणीयम्। ततः शेको होमस्त्रिपुष्करणकः। होम संख्या तो पुरश्चरण जप दशांश रूप एव। निखिल काम्य नवलक्षस्य दशांशं किं भवति? 9,000 90,000 निखिल काम्य द्रव्य विधानान्ते यथाशक्ति जपं कृत्वा तद्दशांशेन होमयेत् इति ज्ञानार्णव वचनात्। तो ज्ञाने निखिल काम्य द्रव्य विधानान्ते यथाशक्तिं जपं कृत्वा तदधांशेन होमयेत् इति ज्ञानार्णव वचनं वर्तते। तेन नित्यद्रव्यस्य स्तुम्भ अन्यतरस्य बाधः। कामना भेदेन किंशुक कौसुम्भ इत्यादि मालती इत्यादिभिः मल्लिका मालती जाति पुष्पैः आज्यमधुप्लुतैः यः होमः भवति तस्य काम्यत्वम्। एकस्तु काम्यत्वं भविष्यति, अपरः भविष्यति पुरश्चर्याङ्गत्वेन होमः। पुरश्चर्याङ्गत्वेन यः होमः क्रियते तत्र मुख्यस्य अर्थात ब्रह्मवृक्षस्य पुष्पाणाम् अभावे वैकल्पिकेन एतेषाम् उपयोगः भवति। स्वातन्त्र्येण यदि कामनाभेदेन क्रियते तर्हि पुरश्चर्याङ्ग होमे बाधा आयाति। तेन नित्यद्रव्यस्य किंशुक कौसुम्भान्यतरस्य बाधः। दोहनमेव चमसस्य काम्यं नित्यत्वस्य बाधकम् इति न्यायात्। गोदोहने नैव चमस्य काम्यं नित्यस्य
बाधकम् इति न्यायात्। ये न्यायः गोदोहनेन कश्चित् जानाति, गोदोहनेन इव ये चमस्य चमसस्य काम्यस्य चमसे यदि गोदोहनं क्रियते तो तस्य नित्यस्य बाधकं काम्यं काम्यत्वं। यदि कामना भेदेन चमसः भाजन विशेषे यदि गोदोहनं क्रियते तस्य काम्यत्वं, किन्तु नित्यं तस्य बाधकं। नित्यं तत्र चमसस्य यज्ञ उपस्करणं भवति, चमसः यज्ञभाण्डं भवति, तस्मिन् गोदोहनं कस्मिंश्चित् कामना विशेषेण भवति। यदि नित्य तत्र बाधकं, नित्यं चमसस्य गोदोहनं चमसशब्दः वर्तते, प्रतिदिनं न करणीयं। तत्र नित्यस्य बाधकं और काम्यस्य काम्यत्वं। यत्तु नित्यहोमं पुरा तद्वत् इहापि योजनीयं। यत्तु नित्यहोमं पुरा कृत्वा काम्यहोमं समाचरेदिति इति अर्णववचनम्, ज्ञानार्णववचनम्। अर्णववचनं तत्तु नैवेद्यान्तर्गत होमोत्तरकालविधानपरम्। नित्यहोमं पुरा कृत्वा काम्यहोमं समाचरेत्। नित्यादि यत्र अनुष्ठानादि वर्तते तत् नित्यानुष्ठाने अनुष्ठानादि नित्यहोमः यत् पुरा प्रतिदिनं चक्रार्चनं कृत्वा तदग्रे पुरा अस्य पूर्वं श्लोकः आसीत्। तत्र चक्रार्चनं कृत्वा मध्यचक्रं वा समर्च्य तदनन्तरं सहस्र जपं कुर्यात्, तदङ्गत्वेन होमः कुर्यात्। तद् नित्यहोमः। नित्यहोमं कृत्वा काम्यहोमं समाचरेदिति अर्णववचनं। तत्तु नैवेद्यान्तर्गत होमोत्तरकालविधानपरं न पुनर्नित्यद्रव्यकरणहोम समुच्चायकम्। तत्तु नित्य किं भवति, यत् प्रतिदिनं यत् होमः क्रियते, श्रीचक्रार्चनं भवति, तदनन्तरं महानैवेद्यार्पणानन्तरं होमः भवति। न पुनः नित्यद्रव्यकरणहोम समुच्चायकं। तत्र नित्यद्रव्यकरण यः होमः भवति तस्य अत्र समन्वयः समुच्चयः तस्मिन् न भवति। राज्यं बहुकृतैरिति तु क्षीरशर्करयोर्बाधनाय। क्षीर इत्यस्य और शर्करा इत्यनयोः अत्र बाधः। अर्थात् क्षीर दुग्धं न योजनीयं, शर्करापि न योजनीयम्। एवं सति यावदपेक्षितस्य काम्यद्रव्यस्य यदि अलाभः तदा काम्ये प्रतिनिधेः यथाशक्ति उपबन्धस्य च। इदानीं काम्यद्रव्यस्य अपेक्षितस्य काम्यद्रव्यस्य तस्मिन् कामना भेदेन कामनया यत् होमादिकं क्रियते तस्य मुख्यस्य द्रव्यस्य अलाभे काम्ये प्रतिनिधेः यथाशक्ति उपबन्धस्य च शास्त्रन्याय कश्चित् भवति। शास्त्रन्यायविरुद्धाद् अप्राप्तौ वाचनिको अपवादः। अर्थात् शास्त्रन्याये कश्चित् शास्त्रन्यायः मीमांसायां वर्तते। तत् न्यायविरुद्धत्वात् यदि कामद्रव्यः काम्यद्रव्यस्य ये लाभः भवति तर्हि तत्र प्रतिनिधेः यथाशक्ति उपबन्धः निरुध्यते, अपवादः भवति। तथा च काम्यहोमप्रकरणन्ते ज्ञानार्णववचनं नानाद्रव्ये पृथग्भूते भागवते किं लिखितं, किन्तु शोभते नात्र सकामत्वविडम्बनं। सकामत्वविडम्बत्व विधि तत्र किं वर्तते, श्रीमद्भागवते सर्वान्ते पाठविधाने वर्तते। तत् पद्मपुराणस्य प्रकरणम् एतत्, किन्तु तत्र पाठे सकामत्वविडम्बनं न भवति। यदि सकामः क्रियते तत्र साफल्यं विधि अधीनं भवति, विध्यधीनं भवति। तो कश्चित् वाग्मी यद्वा वैदुष्यादिकामाः त्रिकोणे हवनं करोति, तो ब्रह्म तत्र यद्विहितं मल्लिका मालिती इत्यादीनां
यद्विहितं ते तैरेव होमः क्रियते तत्र कश्चित् अन्यः तत्र किं प्रतिनिधिः तत्र न भवति, प्रतिनिधिः न भवति यतोहि कश्चित् शास्त्रन्याय इत्यनेन विरुद्धं भवति, विरुद्धात् अप्राप्तो वाचनिको अपवादः। नानाद्रव्ये पृथक्भूतैर्मिश्रितैर्वा वरानने यथाशक्त्या तो मिलितैर्होमं कुर्यात् विचक्षणः। तो नानाद्रव्यै पृथक्भूतैर्मिश्रितैर्वा यथाशक्त्या तो मिलितैर्होमं कुर्यात् विचक्षणः। एवं मल्लिकामालितीभिश्च त्रिमद्भक्तैर्वच वचः पतिरिति वचः पतिरिति संहितायां द्रव्यद्वयस्य एव ग्रहणम् अलाभाभिप्रायेण इति ज्ञेयम्। एवं उत्तरत्रापि उन्नेयम्। मिश्रितैः नाम द्रव्यद्वयस्य मिश्रणम्। करवीरजपा पुष्पाणि आजयुक्तानि पार्वती हुत्वा कर्षयते मंत्री स्वरभूपाताललोषितः चंद्रम कस्तूरिका मिश्रम हुत्वा कुंकुममीश्वरी ततः कंदर्व सौभाग्य सौभाग्योल्लास सामर्थ्यवान भवेत् इत्यादिवत् तत् द्रव्य भेदे कामना भेदेन द्रव्य भेदः अत्र अभिप्रेतम्। अत्रापि जपा करवीरयोर उक्त न्यायेन समुचित्य करणत्वम् द्वंद्व समास बलात्। द्वंद्व समासः करवीर जपा पुष्पाणि आज्ययुक्तानि पार्वती तत्र जपा करवीरयोः समुचित्य करणत्वम् अर्थात उभयोः एकैकं कृत्वा नहीं यद् मिश्रितैर्वा नानाद्रव्ये पृथक्भूतैर्मिश्रिता वा वरानने तस्तत्र तस्य बाधा भवति। ज्ञानार्णवे जपा पुष्पैराजयुक्ते करवीरैः तथा विधैरित्यत्र द्वन्द्वाभावेऽपि प्रकृततन्त्रवचने वचनेन उपसंहार साहित्य विवक्षा। कस्मिन् आसीत् द्वन्द्व समास बलात् इति तु अस्य पक्षः सेतुबन्धकारस्य। ज्ञानार्णवे जपा पुष्पैराज्ययुक्तैः करवीरैस्तथा विधैः। तो जपा पुष्प करवीर इत्यादीनां तत्र जपा और करवीर इत्यनयोर् द्वन्द्वः नास्ति, समुच्चयः नास्ति। चार्थे चकारार्थः भवति तत्र उभयोः जपा करवीरयोः समुचित्य करणत्वं नास्ति। द्वन्द्वाभावे इति प्रकृततन्त्रवचनेन उपसंहारात् साहित्यविवक्षा। तथापि यत् प्रोक्तं ज्ञानार्णवे यद्यपि मूले तत्र द्वन्द्वाभावः वर्तते तथापि साहित्यविवक्षा वर्तते। कथं प्रकृततन्त्रवचनेन अत्र ज्ञापकं क्षीरं मधु च दध्याजं पृथक् हुत्वा वरानन इति वचने पृथक् पदे तत्रापि द्वन्द्वाभावेन एव पार्थक्ये सिद्धे पुनः पृथक् इत्युक्तेः कण्ठरवेण पार्थक्यानुक्तौ मिश्रणानुमिति ज्ञापनार्थत्वात्। तो अत्र सर्व नानाद्रव्ये तत्र नाना उभयोः द्वन्द्व समासेन करवीर जपा इत्यादिवत् संगृहीत्य पृथक् भूतै मिश्रितैर्वा पृथक् एकैकं कृत्वा सम्मिश्र्य तत्र सम्मिश्रणम् अपि जपा करवीरयोः इत्यादिवत् उभयोः यथाशक्त्या तु मिलितैर्होमं कुर्यात् विचक्षण। इदानीं यथाशक्ति इति पदं व्याख्यायते। तेन संहितायां करवीर इत्युपपन्नम्। एतेन संहितायाम् एतेन द्वन्द्वाभावे विशेषतर प्रोक्तं चन्द्रं कर्पूरं कुङ्कुरं कुङ्कुमं केसरम् एतदुभयमेव काम्यद्रव्यम्। उभयं नाम चन्द्रकर्पूरं कुङ्कुमकेसरं कस्तूरिका तु सांस्कारिका संस्कारिका कंदर्पस्य यानि सौभाग्योल्लास सामर्थ्यानि तद्वान् भवति। ज्ञानार्णवे कर्पूरं कुङ्कुमं देवी मिश्रं मृगमदेन हि हवनान मदनो देवी मंत्रिणा विजितो भवेत्। मृगमदेन कस्तूरिका इति अर्थः। एवं सौभाग्येन बहुमार्गः वर्तते कस्तूरिका। 15,000 रूप्यके एक तोलकं मिलति। तो तोलकस्य दशांश भागः 1 ग्राम 1 ग्रामं परिमितम्।
अतएव लिखितं अग्रे बहुमार्गः भविष्यति, अतएव कस्तूरिका तु संस्कारिका। एतदुभयमेव काम्यद्रव्यं, कस्तूरिका तु संस्कारिका। अवभाग्येन विलासेन सामर्थ्येनापि सुब्रते इति हवनान् मदनो देवी मंत्रिणा विजितो भवेत्। चंपकं पाटलादीनि हुत्वा वै श्रियमाप्नुयात्। चंपक पाटल इत्यादीनां अर्थलाभ धनलाभः फलं प्रोक्तम्। एतेन ज्ञान पुरा अस्य खण्डनम् आसीत् उपगतः। अर्थरत्नावलीकारस्य मतम् अनेन खण्डनं कृतं शिवानन्दनाथ। शिवानन्दनाथस्य भ्रम एव इति तत्र वर्तते। श्रीखण्डम् अगुरुं चापि कर्पूरं पुरसंयुतं हुत्वा अमरपुरन्ध्रीणां देवीक्षोभकरो भवेत्। यहापि दासोपि लभते सद्यो लक्षाम्भोरुर्होमतः सुभगो भूयात् लक्षकल्हार होमतः। तत्तत् कामना भेदेन ये दासोपि लभते सद्यः लक्षाम्भोरुह होमतः कमलनालम कमलस्य नालम सकंटक कमलनालस्य होमेन दासोपि लभते, दासः अपि साम्राज्यं लभते। उत्वा फलं त्रिमद्भक्तं स्मृत्वा कृत्वा स्मृत्वा महेश्वरीं खेचरो जायते देवी गत्वा रात्रौ चतुष्पदे त्रिमधु संपृक्तं फलं यदि ऊयते स खेचरी सिद्धिं प्राप्नोति। रात्रौ चतुष्पदे गत्वा फलं मांसं तंत्रांतरवचनात् फलं मांसम इत्यादिना मांसम के केषाञ्चित् मते फलम् इति मांस इत्यस्य फलस्य किं भवति? फलस्य अभ्यन्तरे यद् भवति फलस्य मांसं भवति तस्य होमेन। इति दधि मधुक्षीर मिश्रान् लाजान् महेश्वरी उत्पान बाध्यते रोगै काल मृत्यु यमादिभिः। दधि मधुक्षीर मिश्र लाजा इत्यादिभिः यदि होमः क्रियते स कदानीमपि रुग्णः न भवति और अकाल मृत्यु इत्यादीनि तस्य न भवति। होमो दधि मधुक्षीरलाज्याभिर्वीरवन्दिते रोगहन्ता कालहन्ता मृत्युहन्ता न संशयः। दधि मधुक्षीर लाजादिभिः यदि होमः क्रियते सुरोगान् नाशयति, कालं नाशयति, मृत्युं च नाशयति। एवं मोक्षजनाधिकारके ग्रन्थे काम्य कर्म विस्तरस्य अनुचितत्वं मन्यमानः तंत्रांतरेषु उक्तान् इतोपि अनवधिकान् प्रयोगान् संक्षिप्याः। अस्मिन् ग्रन्थे मुख्यतयास्तु मुमुक्षोरेव अधिकारः। मुख्ये मोक्षपुरुषार्थे पर्यवस्यत्वेनैव धर्मार्थकामादीनां संगतिः इति एतावता प्रोक्तं स्वातन्त्र्येण न। तो काम्यकर्म विस्तरस्य अनुचितत्वं भागवते किं लिखति? श्राद्धे कुर्यात् न विस्तरः। श्राद्धे कुर्यात् न विस्तरः। समस्त मंत्रकल्पोक्तैर् ध्यान होम जपादिभिः प्रयोगा कथिता देवी सिद्धन्त्येव न संशयः। मंत्रकल्पादिषु यत् होम जप इत्यादिभिः ये प्रयोगा कथिताः ते सर्वे सिद्ध्यन्ति इति होमेन। यतो होमः केवलं तेभ्यः एव द्रव्येणैव होमः न भवति, किन्तु मंत्रपूर्वकम् अपि भवति न वा? तो मंत्रस्य जपस्य एव फलं भवति। तो मंत्रेण हुत्वा यत् भवति तत् केवलं तस्य औपचारिकम् एव तावत्। भविष्यति। ओम गणेश बटुकस्तुता सहाय कामान्विता स्मरारिवरविष्टरा कुसुम बाण बाणैर्युता अनंग कुसुमाभिः परिवृता च सिद्धैः स्त्रिभिः
कथं वर्णवद्गदा त्रिपुरसुन्दरि पातु नः। प्रणमामि नारायण प्रणम्यन्ते स्वामीजी। नारायण।